पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तदा आगच्छन्तो पवित्राणि स्नानकाले सदा मम पुष्कर एषते अर्घ्यः उत्तिष्ठन्तु महाभूता ये भूता भूमिपालकाः भूतानामविरोधेन स्नानकर्म समारभे तीर्थदेवते एषति अर्र्यः अतितीक्ष्णमहाकाय कल्पान्तादहनोपम वीरवाय नमस्तोभ्यं मनुज्ञां धातुर्महर्षि भैरवदेवते एषति अर्र्यः विष्णुपादाग्रसम्भूते गङ्गे त्रिपदगामिनी धर्मद्रवेति विख्याता पापं मे हरजानवी जानवी एषते अर्यः जाह्नवी सर्वतः पुण्या ब्रह्महत्याविनाशिनि वारायणास्यां विशेषेण गङ्गापापप्रणाशिनि गङ्गे एषते अर्यः गंगाद्वारे कुशावर्ते बिल्बके पर्वते स्नात्वा कनखले तीर्थे पुनर्जन्मन विद्यते गोदावरी ईशते अर्घ्यः मज्जन्ति मुनयः सर्वे त्वमेकः किं न मज्जसि मुक्तिस्तवद् न जाने स्नानजं फलं नर्मदे एषति अर्यः नर्मदा सरिता श्रेष्ठा सर्वपापप्रणाशिनी बालव्रत कृतं पापं हरते नर्मदा जलं नर्मदे एषति अर्यः गोमती गोमयस्नानं गोदानं गोपीचन्दनं दर्शनं गोपिनाथस्य पंच पञ्चदुर्लभाः गोमती एषति अर्घ्यः प्रभाते वहति गंगा मध्याहने च सरस्वती अप्राणेः सर्वतीर्थानि रात्रो वहति नर्मदा गोमती एषति अर्घ्यः असि वारामणयोर्मध्ये पञ्चक्रोशे महत्फलम् अमरामृत्युमिच्छन्ति इतरेषां तु कथा वाराणसी एषति अर्घ्यः इयं मही महापुण्या महापातकनाशिनी देवी ब्रह्महत्यां वपोहतु मही एषति अर्घ्यः तापत्यां रविवारे तु स्नानं कुर्वन्ति ये नरः न तेषां पुनरावृत्तिः कल्पकोटिशतेरपि ताप्ति एषति अर्घ्यः गुप्तेश्वरे प्रकाशायां रामक्षेत्रे च सुन्दरी सर्वत्र दुर्लभातापि त्रिपुरस्नाने विशेषतः ताप्ति एषति अर्र्यः ॐ हरिर्भागीरथि विप्रा विप्रा भागीरतिहरिभागीरथिहरिविप्रा सारमेकं जगत्रये इति स्नातवः